चापतोडी कृपाडकम् वरदं भीमदंष्ट्रं च नीलांगं वरभूषणम् नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतम् ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहम् मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहम् कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितम् सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम् शनैश्चरशिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति चतुर्भुजं शनिं देवं चापतूडी कृपाणकम् वरदं भीमदंष्ट्रं च नीलांगं वरभूषणम् नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतम् ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहम् मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहम् कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितम् सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम् शनैश्चरशिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुणाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति चतुर्भुजं शनिं देवं चापतूडी कृपाणकम् वरदं भीमदंष्ट्रं च नीलांगं वरभूषणम् नीलमाल्यानुलेपं च नीलरत्नैरलङ्कृतम् ज्वालोर्ध्वमुकुटाभासं नीलगृध्ररथावहम्
मेरुं प्रदक्षिणं कृत्वा सर्वलोकभयावहं कृष्णाम्बरधरं देवं द्विभुजं गृध्रसंस्थितं सर्वपीडाहरं नृणां ध्यायेद्ग्रहगणोत्तमम् शनैश्चरशिरो रक्षेन् मुखं भक्तार्तिनाशनः कर्णौ कृष्णाम्बरः पातु नेत्रे सर्वभयङ्करः कृष्णाङ्गो नासिकां रक्षेत् कर्णौ मे च शिखण्डिजः भुजौ मे सुभुजः पातु हस्तौ नीलोत्पलप्रभः पातु मे हृदयं कृष्णः कुक्षिं शुष्कोदरस्तथा कटिं मे विकटः पातु ऊरू मे घोररूपवान् जानुनी पातु दीर्घो मे जङ्घे मे मङ्गलप्रदः गुल्फौ गुडाकरः पातु पादौ मे पङ्गुपादकः सर्वाणि च ममाङ्गानि पातु भास्करनन्दनः य इदं कवचं दिव्यं सर्वपीडाहरं नृणां पठति श्रद्धया युक्तः सर्वान् कामान् वाप्नुयात् इह लोके सुखी भूत्वा पठेन्मुक्तो भविष्यति इति श्रीपद्मपुराणे श्रीशनिकवचम्।